मत्तानां मत्तानां मत्तानाम् इन्द्रियाणाम् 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 कृतविषय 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 महाकानन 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 क्रीडनानां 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 सृष्टं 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 चक्र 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 ईश्वरेण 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 ग्रहणधिषणया ग्रहणदिशनया ग्रहणधिशनया वारिवत् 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 वारणानां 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 गम्भीरं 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 यन्त्र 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 गर्तं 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 कम् कं कम् अपि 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 कृतधियः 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 मन्वते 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 यत् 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 प्रदेयात् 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 अस्थूलाम् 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 संविदं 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 वह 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 त्रिजगत् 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 अभिमत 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 स्थूललक्षं स्थूललक्ष्यं स्थूललक्ष्यं तत् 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 अक्षम् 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 मत्तानामिन्द्रियाणां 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 कृतविषय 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 महाकानन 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 क्रीडनानां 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 सृष्टं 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 चक्रेश्वरेण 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 ग्रहणधिषणया ग्रहणदिशनया ग्रहणधिशनया वारिवत् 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 वारणानां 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 वारिवद्वारणानां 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 गम्भीरं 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 यन्त्रगर्तं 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 कमपि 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 कृतधियो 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 मन्वते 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 यत्प्रदेयात् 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 अस्थूलाम् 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 संविदं वह संविदं वह संविदं वह त्रिजगदभिमत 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 स्थूललक्षं स्थूललक्ष्यं स्थूललक्ष्यं तदक्षं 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 मत्तानामिन्द्रियाणां कृतविषयमहाकाननक्रीडनानां मत्तानामिन्द्रियाणां कृतविषयमहाकाननक्रीडनानां मत्तानामिन्द्रियाणां कृतविषयमहाकाननक्रीडनानां सृष्टं चक्रेश्वरेण ग्रहणधिषणया वारिवद्वारणानां
सृष्टं चक्रेश्वरेण ग्रहणधिशनयवारिवद्वारणानां सृष्टं चक्रेश्वरेण ग्रहणधिशनयवारिवद्वारणानां गम्भीरं यन्त्रगर्तं कमपि कृतधियो मन्वते यत्प्रदेयात् गम्भीरं यन्त्रगर्तं कमपि कृतधियो मन्वते यत्प्रदेयात् गम्भीरं यन्त्रगर्तं कमपि कृतधियो मन्वते यत्प्रदेयात् अस्थूलां संविदं वः त्रिजगदभिमतस्थूललक्ष्यं तदक्षम् अस्थूलां संविदं वः त्रिजगदभिमतस्थूललक्ष्यं तदक्षम् अस्थूलां संविदं वः त्रिजगदभिमतस्थूललक्ष्यं तदक्षम् मत्तानामिन्द्रियाणां कृतविषयमहाकाननक्रीडनानां सृष्टं चक्रेश्वरेण ग्रहणधिषणया वारिवद्वारणानां गम्भीरं यन्त्रगर्तं कमपि कृतधियो मन्वते यत्प्रदेयात् अस्थूलां संविदं वः त्रिजगदभिमतस्थूललक्ष्यं तदक्षम्